पुरुषो विघ्नरूपस्य सहस्रजिदनन्दजते इष्टो विशिष्टशिष्टेशाशिगण्डीनकुशो वृष्टासुदेवो मृदत्तानो राजदेवः पुरन्दरा प्रविन्दाक्षा पद्मदर्पशरीरभृत् महादिगन्तो वृद्धक्षणलक्षण्यो लक्ष्मीवान् समिकञ्चया निश्चरो दर्पतो दृप्तो उत्तरोदापराजितः विश्वमूर्तिं महामूर्तिर्तीर्थमूर्तिर्मूर्तिमान् अनेकमोहम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो मारुतो सर्पो महाभूतो महानिधिः कुमुदकुन्दरकुन्दः पर्जन्यस्तावत् सत्त्ववान् सात्विकः सत्यधर्मपरायणः अभिप्रायः शिवप्रीतो रविर्विरोचनः सूर्यः कविर्वरीकरः केशलो दक्षो दक्षिणक्षमिणावरपुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पितः तरूपोरन्तश्रीर्जितमन्यर्भयापः चतुरस्रो खगुरात्मा मेत्रो भूरि दक्षिणः सोमो कृतपः सोमः पुरुजित् पुरुषोत्तमः विनयोजेन सत्यसन्धोदाचार्यः सात्वताम्पतिः जीवो विनीता साक्षी मुकुन्दो मितविक्रमः अम्बो निधनदन्तात्मा महोदधिषेयोन्तकः अजो महाका स्वाभाव्योजितमित्रो ब्रह्मो मेदिनीपतिः शिवदस्सिराजक्षो महाशृङ्गाकटान्तग्रत् महावराहो गोविन्दा सुषेणा कनकाङ्गदी विष्णुर्गतिसत्तमः सुधर्मा कण्ठपुरुषुर्दारुणो द्रविणप्रद दिवसः सर्वदिव्यासो वाचस्पतिर्योनिजः श्रीधः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रिया श्रीमान् मूर्तिमान अनेक मूर्ति व्यक्तः शतमूर्ति शतानन एकोनैकहासादिव्यपदमुत्तमम् गुणागतिः अव्ययः पुरुषः साक्षी चेतस्योऽक्षर एव च योगो योगविधान्येता प्रधान पुरुषेश्वरः नारसिंहवपुर्धीमान् केशवः पुरुषोत्तमः सर्वशिवस्ताणुर्भूतानिर्निर्दयव्यः सम्भवो भावनो भर्ता अमोघपुण्डरीकाक्षो वशकर्मा वृषाकृतिः रुद्रो भवशिरा भद्रो मधुः अतीन्द्रियो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महात्प्रतिमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभासुतपः पद्मनाभः प्रजापतिः अमृतसिंहः सन्दाता सञ्जमातिरः अजो दुर्दर्शनाशास्ता विस्तृताग्नि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रपा आवर्तनो निवृतात्मा कव्रता सम्प्रमर्दनः आसम्पत्तो वैनी अनिसोदरणीधरो दत्तता सत्पिता साधु चन्दुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टाशिष्टकृत्युचि मनुष्य विविक्ताशिष्टादरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरोपो बृहद्रोपः लिपिविष्टः प्रकाशः सत्यधर्मपराक्रमः कृत्युतावर्तो नैकमायो महाजनः
मुक्तानां परमाङ्गति अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदानेता प्रधानपुरुषेश्वर नारसिंहो श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वनिबन्धानुर्भोगादिन्नितिरम्ययार्षादृतज्ञग्रात्मवान् सुदेशशरणं शर्मा विश्वरेता प्रजाभव अहः संवत्सरो व्याळः प्रत्येकसर्वदर्शन अजः सर्वेशरसिद्धा सिद्धि सर्वादरच्युता वृषाकपिरमेयात्मा सर्वयोगविनिःसृता वसुर्वसुमना सत्या समात्मा संविदः समा अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृति रुद्रो बहुशिरा वक्रो विश्वयोनिषु शिश्रवा अमृतशाश्वतस्थाणुर्वराहो महातपा सर्वदा सर्वगर्भानुर्विश्वसेनो जनार्दन वेदो वेदवदोव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षस्वराध्यक्षो धर्माध्यक्षकृताकृता चतुरात्मा चतुर्व्यूहा चतुर्दंशचतुर्भुजा राजिष्णुर्भोजनं भोक्ता सहिष्णुश्चतुरादितः अनघो विजयो नेता विश्वयोनिः पुनर्वसो उपेन्द्रो वामनप्रांशो रमोघस्सुचिरोर्जिताम् अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमाम् वेद्यो वैद्य सदा योगी वीरः माधवो मतो अतीन्द्रियो महामायो महस्साहो महाकला महाबुद्धिर्महावीरो महाशक्तिर्महादिति